श्री वाराही कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः श्रीवाराही देवता। ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानम् ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादि मातृभैरवसेवितां ज्वलन्मणिगणप्रोक्त मकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीं मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिफलप्रदम् पठे त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदं वाताळीमिशिरः पातु घोराहीपालमुत्तमं नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्दिनी पातु मुखं मे पातु जम्बिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता नाभिञ्च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च केदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तथा चण्डोच्चण्डश्चोरुयुग्मं जानुनी शत्रुमर्दिनी जङ्घाद्वयं भद्रकाली महाकाली च गुल्पयोः पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षणी तथा युक्तायुक्तस्थितं नित्यं सर्वपापप्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षणतत्परं समस्तदेवता सर्वं सव्यं विष्णोः पुरार्दने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथाविधं भूतगणा न स्पृशन्ति कदाचन आपदशत्रुचोरादि ग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षा रक्षार्ति सर्वदा इति श्रीरुद्रयामलतन्त्रे श्रीवाराही कवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। श्रीगरुडकवचम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः मम गरुडप्रसादसिद्ध्यर्थे जपे विनियोगः शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नकानकायुधः पातु कक्षौ मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाकरः ऊरू पातु महावीरः जानुनी चण्डविक्रमः जङ्गे दण्डायुधः पातु गुल्पौ विष्णुरथः सदा सुवर्णः पातु मे पादौ तार्क्ष्यः पादाङ्गुली तथा रोमकूपाणि मे वीरः त्वचं पातु भयापहः इत्येवं दिव्यकवचं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति
त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः द्वादशाकं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम् इति श्रीनारदगरुडसंवादे श्रीगरुडकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।